श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीगुरुभ्यो नमः। శ్రీమన్నారాయణీయం 72వ దశకం. శ్రీమన్నారాయణీయం ద్విసప్తతితమం దశకం. కంసోऽथ नारदगिरा व्रजवासिनं त्वाम् आकर्ण्यदीर्ण हृदयः सहि गान्धिनेयम् आहूय कार्मुकमखच्छलतो भवन्तम् आनेतुमेन महिनो दहिनाथ शायिन्. कंसोऽथ नारदगिरा व्रजवासिनं त्वाम् आकर्ण्यदीर्ण हृदयः सहि गान्धिनेयम् आहूय कार्मुकमखच्छलतो भवन्तम् आनेतुमेन महिनो दहिनाथ शायिन्. अक्रूर एष भवधङ्घ्रिपरश्चिराय त्वद्वर्षनाक्षममनः क्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरितरं बभार. अक्रूर एष भवधङ्घ्रिपरश्चिराय तद्वर्षनाक्षममनः क्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरितरं बभार. सोऽयं रथेन सुकृती भवतो निवासं गच्छन् मनोरथगणांस्त्वयि धार्यमानान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात्. सोऽयं रथेन सुकृती भवतो निवासं गच्छन् मनोरथगणांस्त्वयि धार्यमानान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात्. सोऽयं रथेन सुकृती भवतो निवासं गच्छन् मनोरथगणांस्त्वयि धार्यमानान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात्. द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्प्रक्ष्यामि किंचिदपि नाम परिष्वजेयं किं वक्ष्यते स खलु मां क्व नु वीक्षितः स्यात् इत्थं निनाय स भवन्मयमेव मार्गम्. द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्प्रक्ष्यामि किंचिदपि नाम परिष्वजेयं किं वक्ष्यते स खलु मां क्व नु वीक्ष्यते स्यात् इत्थं निनाय स भवन्मयमेव मार्गम्. भूयः क्रमादभिविशन् भवदङ्घ्रिपूतं बृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं किं देशान्तरमवाप न पङ्कजाक्ष. भूयः क्रमादभिविशन् भवदङ्घ्रिपूतं बृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं किं देशान्तरमवाप न पङ्कजाक्ष. पश्यन्न वन्दत भवद्विहृतिस्थलानि पांसुष्वेष्ठित भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजना हि तदापि जाताः एवं तु भक्तितरला विरलाः परात्मन्. पश्यन्न वन्दत भवद्विहृतिस्थलानि पांसुष्वेष्ठित भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजना हि तदापि जाताः एवं तु भक्तितरला विरलाः परात्मन्. पश्यन्न वन्दत भवद्विहृतिस्थलानि पांसुष्वेष्ठित भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजना हि तदापि जाताः एवं तु भक्तितरला विरलाः परात्मन्. सायं सका गोपभवनानि भवच्चरित्रा गीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरितेन किलोह्यमानो गच्छन् भवद्भवन
सन्निधिमन्वयासीत्। सायं स गोपभवनानि भवच्चरित्रगीतामृतप्रसृत कर्णरसायनानि पश्यन् प्रमोदसरितेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिमन्वयासीत्। तावद्ददर्श पशुदोहविलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तं भुवन्भवन्तमयमग्रजवन्तमन्तः ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्तम्। तावद्ददर्श पशुदोहविलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तं भूमन्भवन्तमयमग्रजवन्तमन्तः ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्तम्। सायन्तनाप्लवविशेषविविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नातिप्रपञ्चधृतभूषणचारुवेशौ मन्दस्मितार्द्रवदनौ स युवां ददर्श। सायन्तनाप्लवविशेषविविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नातिप्रपञ्चधृतभूषणचारुवेशौ मन्दस्मितार्द्रवदनौ स युवां ददर्श। दूराद्दत्तात् समवरुह्य समन्तमेनम् उत्थाप्य भक्तकुलमौलिमथोपगूहन् हर्षान्विताक्षरगिराकुशलानुयोगी पाणिं प्रगृह्य सबलोधगृहं निनेथ। दूराद्दत्तात् समवरुह्य समन्तमेनम् उत्थाप्य भक्तकुलमौलिमथोपगूहन् हर्षान्विताक्षरगिराकुशलानुयोगी पाणिं प्रगृह्य सबलोथगृहं निनेथ। नन्देतसाकममिताधरमर्चयित्वा तं यादवं तदुदितां निशमय्यवार्तं गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिहतेन निशामनैषीः। नन्देन साकममिताधरमर्चयित्वा तं यादवं तदुदितां निशमय्यवार्तां गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिहतेन निशामनैषीः। चन्द्रागृहे किमुत चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे धूर्तो विलम्बित इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथपायाः। चन्द्रागृहे किमुत चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे धूर्तो विलम्बित इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथपायाः। नारायण अखिलगुरो भगवन्नमस्ते इति द्विसप्तितमदशकं समाप्तं। सर्वं श्रीकृष्णार्पणमस्तु। శ్రీమన్నారాయణీయం 73వ దశకం. శ్రీమన్నారాయణీయం त्रिसप्ततितमं दशकं. श्रीकृष्णस्य मधुरायात्रा. निशमय्य तवाथयानवार्तां भृशमर्ताः पशुपालबालिकास्ताः किमिदं कथं नितीमाः समवेताः परिदेवतान्यकुर्वन्। निशमय्य तवाथयानवार्तां भृशमर्ताः पशुपालबालिकास्ताः किमिदं क्वतं नितीमाः समवेताः परिदेवतान्यकुर्वन्। करुणानिधिरेश नन्दसूनुः कथमस्मान् विसृजेदन्यन्यनाथाः बत नः किमुदैवमेवमासीत् इति तास्त्वद्गतमानसा विलेपुः। करुणानिधिरेश नन्दसूनुः कथमस्मान् विसृजेदनन्यनाथाः बत नः किमुदैवमेवमासीत् इति तास्त्वद्गतमानसा विलेपुः।
करुणानिधिरेश नन्दसूनुः कथमस्मान् विसृजेदनन्यनाथाः बत नः किमुदैवमेवमासीदिति तास्त्वद्गतमानसा विलेपुः चिरमप्रहरे प्रतिष्ठमानः सह पित्रा निजमित्रमण्डलैश्च परितापभरं नितम्बिनीनां शमयिष्यन् व्यमुचः सखायमेकम् चिरमप्रहरे प्रतिष्ठमानः सह पित्रा निजमित्रमण्डलैश्च परितापभरं नितम्बिनीनां शमयिष्यन् व्यमुचः सखायमेकन् अचिरादुपयामि सन्निधिं वो भवता साधुमयैव सङ्गमश्रीः अमृताम्बुनिधौ निमज्जयिष्ये द्रुतमत्याश्वसिता वधूरकार्षीः अचिरादुपयामि सन्निधिं वो भवता साधुमयैव सङ्गमश्रीः अमृताम्बुनिधौ निमज्जयिष्ये धृतमित्याश्वसिता वधूरकार्षीः सविषादभरं सयाञ्चमुच्चैः अतिदूरं वनिताभिरीक्ष्यमाणः मृदु तद्दिशपातयन्नपाङ्गान् सबलो क्रूररथेन निर्गतो भूः सविषादभरं सयाञ्चमुच्चैरतिदूरं वनिताभिरीक्ष्यमाणः मृदु तद्दिशपातयन्नपाङ्गान् सबलो क्रूररथेन निर्गतो भूः अनसा बहुलेन वल्लभानां मनसा चानुगतोऽथ वल्लभानां वनमार्तमृगं विषन्नवृक्षं समतीतो यमुनातटीमयासीः अनसा बहुलेन वल्लभानां मनसा चानुगतोऽथ वल्लभानां वनमार्तमृगं विषन्नवृक्षं समतीतो यमुनातटीमयासीः माय निमज्य वारिणि त्वाम् अभिवीक्ष्याथ रथेऽपि गान्धिनेयः विवशो जनिकिन्विदं विभोस्ते ननु चित्रं त्ववलोकनं समन्तात् नियमाय निमज्य वारिणि त्वामभिवीक्ष्याथ रथेऽपि गान्धिनेयः विवशो जनिकिन्विदं विभोस्ते ननु चित्रं त्ववलोकनं समन्तात् पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे अरिकम्बुगदाम्बुजैः स्फुरन्तं सुरसिद्धौघपरीतमालुलोके पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे अरिकम्बुगदाम्बुजैः स्फुरन्तं सुरसिद्धौघपरीतमालुलोके सतता परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः अवलोक्य पुनश्च हर्षसिन्धोः अनुवृत्त्या पुलकावृतो ययौ त्वां सतता परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोरनुवृत्त्या पुलकावृता ययौ त्वाम् किमु शीतलिमा महाञ्जले यत् पुलकोऽसाविति चोदितेन तेन अतिहर्षनिरुत्तरेण सार्धं रथवासी पवनेश पाहि मां त्वं किमु शीतलिमा महाञ्जले यत् पुलकोऽसाविति चोदितेन तेन अतिहर्षनिरुत्तरेण सार्धं रथवासी पवनेश पाहि मां त्वं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं
विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं नारायण अखिलगुरो भगवन्नमस्ते इति 3सप्ततितमदशकं सम्पूर्णम्। सर्वं श्रीकृष्णार्पणमस्तु।